काल आपण श्रीसुप्त घेतलं आज परमपूज्य वासुदेवानंद सरस्वती स्वामी महाराज टेंबे स्वामी महाराज यांनी वासिनी जी भवानी आहे जगदंबा आहे तिचं स्तोत्र रचलेलं आहे हे स्तोत्र आज आपण घेणार आहोत नमोस्तुते महादेवी शिवे प्रसीद वेद विनुते जगदम्ब प्रसीदवेदविनुते जगता जगतामादिभूता त्वम् जगत्त्वम् जगदाश्रया एकाप्येकरूपाणि जगदम्बनमोऽस्तु ते सृष्टिस्थितिविनाशानाम् हेतुभूते तु भूते मुनिस्तु ते प्रसीददेवविनुते जगदम्बनमोऽस्तु ते सर्वेश्वरी नमस्तुभ्यम् सर्वसौभाग्यदायिनि सर्वशक्तियुते नन्ते जगदम्बनमोऽस्तु ते विविधरिष्टशमनी प्रसीद प्रसीददेवि ललिते जगदम्बनमोऽस्तु ते प्रसीद सिन्धो त्वत्तः कारुणिकापरा यतो नास्ति महादेवी जगदम्बनमोऽस्तु ते शत्रुञ्जहि जयन्देही देहि सर्वान् कामांश्च देहि मे भयं नाशयरोगांश्च जगदम्बनमोऽस्तु तेहि ते जये शम्भोरदायिते महामते कुलदेवी नमोस्तुते सदा हृदि में तिष्ठयतो सि सर्वदा तुलजा पुरवासिना देव्या स्तोत्रमिदं परम यह पठे प्रयतो भक्त्या सर्वान कामान स आपनुयात इति श्रीमद् परमहंस परिव्राजकाचार्य श्री वासुदेवानन्दसरस्वतीविरचितं तुळजापुरवासिनीदेव्या स्तोत्रम् सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः